ॐ वीरपुरुषाय नमो नमः। हरिः ॐ आनो भद्रः क्रतवो जन्तु विश्वतो दब्दासु अपरीतास उद्भिदाः देवानो यथा सवमित्प्रदे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्रः सुमतिर्जूयताम् देवानागं रतिरविनो निवर्तताम् देवानागं सखमुपसीदिमा वयं देवानि आयुः प्रतिरन्तु जीवसे तान् पूर्वया निविदाहुमहे वयं भाग्यं मित्रमदितिं दक्षमृत्विदम् अर्जमाणं वरुणगं सोमेमश्विना सरस्वती नः शुभगामयत्करत् तन्नो वातो मायो भुग्वातु भीषजन्तन्माता पृथिवी तत्पिता द्यौः तद्ग्वाणः सोमसुतो मायो भुवतस्तस्विना शृणतं धिष्णा जुवम् तमीशानं जगत्पक्षस्पतिं धियं जिन्नमवसे भूमये वयं पूखानो यथा वेदसां सद्वृधे रक्षिता पायुर्दद्धा स्वस्तये स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहदस्वा मरुतः प्रस्मिन्मातरः शुभं जावानो विदधि कुजग्मयः अग्निर्जिह्वा मानवः सूरचक्षुषो विश्वेनो देवा अवसागमन्यः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्जत्राः स्थिरैरङ्गैस्तुष्ट्वागुंसस्तनोर्भिर्वशीमहि देवहितं जदायुः सतमिन्न शरदो अन्तिदेव यत्र न शक्ता जरसन्तु नो नाम पुत्रासु यत् पितरो भवन्ति मानो मद्यादिविखता युरगन्तोः आदितिर्देवोरादिकरं दरिच्छमदितिर्माता स पिता स पुत्राः विश्वे देवा अदितिः पञ्च जना आदितिर्जातमदितिर्जनित्वम् ॐ द्यौः शान्तिरन्तरिक्षगं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधिः यतो यतः समीहसि ततो नो अभयं कुरु नः कुरु प्रजाभ्यो भयं नः पशुभ्यः ॐ गणानां त्वा गणपतिगुं घवामहे प्रियाणां त्वा प्रियपतिगुं घवामहे निधीनां
त्वा निधिपति गुङ्गावामहे वसोमम् आहमजानि गर्भदमा त्वं जासि गर्भदम् ॐ अम्बे अम्बिके अम्बालिके नमामि अतिकश्यन सस्वकः सुभद्रकां काम्पीलवासिनीम् श्रीश्चते लक्ष्मीशपत्नां बाहोरात्रे पार्श्वे नक्षत्राणि रूपमस्मिनौ व्याप्तम् ईशन्निखाणां मुम्बैखाणां सर्वलोकैखाणां हरिः ॐ शान्तिर्भवतु ॐ श्रीमन्महागणाधिपतये नमः ॐ श्रीलक्ष्मीनारायणाभ्यां नमः ॐ श्री उमामहेश्वराभ्यां नमः ॐ श्रीवाणी हिरण्यगर्भाभ्यां नमः ॐ श्री सखीपुरन्तराभ्यां नमः ॐ श्री मातपितृचरणकमलेभ्यो नमः ॐ इष्टदेवताभ्यो नमः ॐ कुलदेवताभ्यो नमः ॐ ग्रामदेवताभ्यो नमः ॐ स्थानदेवताभ्यो नमः ॐ वास्तुदेवताभ्यो नमः ॐ सर्वेभ्यो देवेभ्यो नमः ॐ सर्वेभ्यो ब्राह्मणेभ्यो नमः ॐ सीतारामाभ्यां नमः ॐ श्रीराधाकृष्णाभ्यां नमः ॐ हं हनुमन्ते नमः ॐ श्री सद्गुरुचरणकमलेभ्यो नमः ॐ सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः ॐ सुमुखश्चैकदन्तस्य कपिलो गजकर्णकः लम्बोदरस्य विकटो विघ्नासो विनायकः धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशैतानि नामानि यः पठे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे चैव विघ्नस्तस्य न जायते शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीष्टार्थसिद्ध्यर्थ पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलम् ईशां हृदयस्थो भगवान् मङ्गलाय तनो हरिः तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवलं तदेव लक्ष्मीपते ते ध्रुवं स्मरामि लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः ईशां इन्द्रियवरिष्यामो हृदयस्थो जनार्दनः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयोर्भूतो ध्रुवानितिर्ममितिर्मम अनन्याश्चिन्त्यन्ते मा ये जनाः पारुपास्ते तेषां नियुक्ताभियुक्तानां योगक्षेमं महाम्यहम् स्मृति सकलकल्याणं भाजनं यत्र जायते।
पुरुषं तां यं नित्यं भृजयामि शरणं हरिं सर्वेश्वरं त्रयस्त्रो भुवनेश्वरः देवादिसन्तो नः सिद्धिं ब्रह्मेशां जनार्दनः विश्वेशां माधवं दण्डिं दण्डपाणिं च भैरवं वन्दे काशीगुहां गङ्गा भवानी मणिकार्णिकां वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा विनायकं गुरुभानु ब्रह्मा विष्णु महेश्वर सरस्वती प्रणम्यादौ सर्वकार्यार्थसिद्धये ॐ श्रीमन्महागणाधिपतये नमः।